सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् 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 सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम्
सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् सर्वमङ्गलमाङ्गल्यं
सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं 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 सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं
सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं
सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम् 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 सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम्
सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं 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 सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं
सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुरारोग्यमैश्वर्यम्।